नमस्कारः। सम्प्रति वार्ताः। एकं राष्ट्रम् एकं निर्वाचनम्। प्रशासनम् अद्य एकं राष्ट्रम् एकं निर्वाचनम् इति निर्वाचनेन सम्बद्धानि विधेयकानि संयुक्तसंसदीयसमितये प्रेषयिष्यति, यस्मिन् 31 सांसदाः सम्मिलिताः भविष्यन्ति। अपरत्र अस्यां समित्याम् 21 लोकसभायाः सदस्याः 10 राज्यसभासदस्याः च सम्मिलिताः सन्ति इति। सांसदेषु भाजपेति दलस्य नेतारः पी चौधरी, अनुरागसिंहठाकुरः, पुरुषोत्तमभाई रूपाला इत्येते, अपि च काङ्ग्रेस् दलस्य प्रियङ्का गान्धी, मनीष तिवारी, टीएमसी इत्येतस्य दलस्य कल्याण बेनर्जी, एनसीपी इति दलस्य सुप्रिया सुलेः च सम्मिलिताः। अमितशाहः। केन्द्रीयगृहमन्त्री अमितशाहः अद्य नवदिल्ल्याम् एकस्य उच्चस्तरीयसुरक्षोपवेशनस्य अध्यक्षतां करिष्यति। उपवेशनम् इदं प्रामुख्यत्वेन सुरक्षाविषयेषु केन्द्रितं भविष्यति, यस्मिन् जम्मूकाश्मीरस्य स्थितिम् आलक्ष्य चर्चा चर्चिष्यते। एतस्मिन् सम्मेलने जम्मूकाश्मीरस्य उपराज्यपालः मनोज सिन्हा इत्येषः राष्ट्रियसुरक्षापरामर्शदः अजितडोबलः, केन्द्रीयगृहसचिवः गोविन्दमोहनः, गुप्तचरविभागस्य निर्देशकः तपनडेकाः, थलसेनाध्यक्षः जनरल् उपेन्द्रद्विवेदी, अन्ये च वरिष्ठाधिकारिणः अपि च भागग्रहणाय आयान्ति। जून् मासे आयोजितस्य जम्मूकाश्मीरस्य सुरक्षास्थितिं समादाय इदं पञ्चमासान्तरम् अन्यं सम्मेलनं विद्यते। राष्ट्रीयमान्वेषणाभिकरणम्। राष्ट्रीयमान्वेषणाभिकरणेन अन्तरराज्यीय दुर्व्यापारप्रकरणे 4 राज्येषु बहुविधस्थलेषु अन्वेषणं कृतम्। ह्यः बिहार 12 स्थानेषु, नागाल्याण्डस्य 3 स्थानेषु, हरियाणा एतस्मिन् स्थाने, जम्मूकाश्मीरस्य च एकस्मिन् स्थाने अन्वेषणाभियानमिदं प्रचलितम्। प्रक्रियावधौ अनेन अभिकरणेन अनेकानि निषिद्धानि शस्त्राणि अधिगतानि। अन्यानि आपराधिकपत्राणि अतिरिच्य एकं कारयानं 94,013 लक्षं यावत् धनराशयः च गृहीताः। अत्रावधौ अभिकरणेन सूचितं यत् येषाम् आशङ्कितानां परिसराणाम् अन्वेषणं जातं ते पूर्वं निगडिताः अभवन् अपि च एकस्मिन् प्रकरणे आरोपपत्रप्रदातृभिः 4 आरोपिभिः सम्बद्धाः वर्तन्ते इति। प्रधानमन्त्री सहायता राशिः। प्रधानमन्त्री नरेन्द्रमोदी मुम्बय्यां जातायां नौकायनदुर्घटनायां मृत्युं प्राप्तानां जनानां परिवारान् प्रति संवेदनां प्रकटितवान्। प्रधानमन्त्री व्रणितेभ्यः प्रार्थनां कृतवान्, उक्तवान् च यत् मृतकानां प्रत्येकस्मै परिवाराय प्रधानमन्त्री राष्ट्रियसाहाय्यकोषात् 2 लक्षरूप्यकाणि प्रदास्यते। अपरत्र व्रणितेभ्यः 50,000 रूप्यकाणि प्रदास्यते इति। निर्वाचन आयोगः। दिल्लीनिर्वाचनम्। निर्वाचनायोगेन ह्यः आगामिनः वर्षस्य आरम्भे दिल्लीविधानसभानिर्वाचनस्य सञ्जातायाः विषये उपवेशनं कृतम्। आयोगेन दिल्लीमुख्यमन्त्रीनिर्वाचनपदाधिकारिभिः, आरक्षिप्रशासनाधिकारिभिः सह संवादो विहितः।
70-सदस्यात्मिकायाः दिल्लीविधानसभायाः कार्यालयम् आगामिवर्षस्य फरवरी मासस्य 23 दिनाङ्के समाप्तिं याति। निर्वाचनस्य घोषणायाः पूर्वमेव शासनारूढाम् आपदलं सर्वेषां विधानसभास्थानानां कृते प्रत्याशिनां नामानि प्रकाशितवत्। काङ्ग्रेस् दलेन निर्वाचनाय 21 प्रत्याशिनां नामानि अत्र घोषितानि। भाजपादलेन अधुनापि प्रत्याशिनां नामानि न घोषितानि। क्रिकेट् इति 20-20 अन्ताराष्ट्रीय क्रिकेट् प्रतिस्पर्धायाः तृतीया अन्तिमा च स्पर्धा अद्य नवी मुम्बय्याः डी.वाई. पटेल् क्रीडाङ्गणे भारत-वेस्ट् इण्डीस् दलयोः मध्ये भविष्यति। शृङ्खलायाम् 1-1 इत्यङ्केन समाना एवास्ति इति वार्ताः।